बर्ह्यस्तवे शिवां गिरिव्रतां कुरु माहि पुंसीः पुरुषं जगत् शिवेन वचसा त्वा गिरिशाच्छावदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत् अध्यवोचदति वक्ता प्रथमो दैत्योऽभिषक् अहेकश्च सर्वाः जम्पयन् सर्वाश्च यातु धान्यः असौ यस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः ये चेमागुं रुद्रा अभितो दिक्षुश्रिता सहस्रशो वैशाकुन्तेन हीमहे असव्यो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदहार्यः उतैनं विश्वा भूतानि सदृष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीरुषे अधो ये अस्य सत्त्वादोऽहं तेभ्यो करन्नमः प्रमुञ्चतन्वनस्त्वमुपयोराग्नियोर्जा याश्च देहस्तरिषवः परादा भगवो वप अवनद्यतनुस्त्वगुं सहस्राक्षशते कृते निशीय शल्यानामुखा शिवो नः सुमना भव विद्यं तनुप्रपत्तिनो विशल्योपाणवागुं पुरा अनेशन्नस्येषव आहुरस्य निषङ्गतिः या देहेतिर्मीरुष्टमास्ते बभूव ते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधायानाददाय विष्णवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अतो यनिषुतिस्तवारे अस्मन्निदेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यबाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्मिञ्जराय द्विषीमते पतीनां पतये नमो नमो बभ्रुषाय विव्याधिनेतानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तदामिने क्षेत्राणां पतये नमो नमः सूताय अन्त्याय वदानां पतये नमो नमो रोहिताय स्तपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नमः उच्चैः घोषाय क्रन्दयते पत्नीनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः। नमः सहमानाय निव्याधिनः व्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिणे सेनानां पतये नमो नमो निषङ्गिण इषुधिपते तस्कराणां पतये नमो नमो पञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निचेरते परिचराय रण्यानां पतये नमो नमः सृडाविभ्यो जिघागुं सद्यो मुष्णतां पतये नमो नमो सिमद्भ्यो रक्तं चरभ्यः प्रकृन्तानां पतये नमो नमः उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो नमः इषुमद्भ्यो लन्वाविभ्यश्च वो नमो नमः आदन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छभ्यो विसुजभ्यश्च वो नमो नमोऽस्यभ्यो विद्यभ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्योऽश्वपतिभ्यश्च वो नमः नाव्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नमः उगणाभ्यस्त्रिगुंहतेभ्यश्च वो नमो नमो कृत्सेभ्यो कृत्सपतिभ्यश्च वो नमो नमो प्राणेभ्यो प्राणपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो माढ्याक्षुल्लभेभ्यश्च वो नमो नमो रतिभ्यो रतेभ्यश्च वो नमो नमो रतेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः कुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः शिवभ्यो दण्डपतिभ्यश्च वो नमो नमो मृगयुभ्यः श्वनिभ्यश्च वो नमो नमः श्वभ्यः श्वपतिभ्यश्च वो नमः। नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रीकण्ठाय च नमः प्रवर्तिने च व्युत्प्रकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो वीरुष्टमाय चेषुमते। नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्वने अग्र्याय च प्रथमाय च नम आशवे चाजिराय च नमः शीघ्र्याय च शीघ्राय च नम ऊर्ध्याय च नमः स्रोतस्याय च दीर्घाय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो बुद्ध्याय च नमः सोऽप्याय च त्रिसर्याय च नमो याम्याय च क्षेम्याय च नम उर्वर्याय च कल्याय च नमः श्लोक्याय चावसान्याय च नमो वन्याय च कक्षाय च नमः स्वदाय च प्रतिस्ववाय च नमः आशुषिणाय चाशुरदाय च नमः शूराय च वदेन्ते च नमो वर्णिने च वरूदिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हरण्याय च नमो दृष्णवे च प्रमृशाय च नमो धूताय च प्रहिताय च विशङ्गिने शेषतिमते च नमस्तीक्ष्णे च वेचायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नीत्याय च नमः श्रोत्याय च सरस्याय च नमो नाद्याय च वैषन्धाय च नमो वट्याय च नमो वर्ष्याय च नमो मेघ्याय च विद्युद्ध्याय च नम ईद्रियाय च नमो स्तव्याय च वास्तुभाय च। ॐ नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्काय च पशुपतये च नम उग्राय च भीमाय च नमो अन्त्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनीयसे वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवतराय च नमस्तीत्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लात्याय शिवत्याय च प्रवाह्याय च कपिलस्तये च नमो घोष्याय च कृत्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेष्ट्याय च नमः पागुंसव्याय च रजस्याय च नमः हरिभ्याय च नमो लोक्याय चोलक्याय च नमः ऊर्जाय च सूर्याय च नमः पर्णाय च पर्णशक्त्याय च नमो बगुरमाणाय च विघ्नते च नमः आर्तिपदे च प्रत्युपदे च नमो वक्किरिकेभ्यो देवानागुमिदेभ्यो नमो भ्यो नमो विचिन्वत्केभ्यो नम आमिभतेभ्यो नम आमिवत्केभ्यः द्रपि अन्धसस्पति दरिद्रन्नुलोहिता येषां पुरुषाणां येषां पशूनां मा भेर्मा रोमो येषां किञ्चनामनत् रुद्रोदनोमयस्पतिक्षयद्वीराय विधेमते यच्छन्दयोश्चन्द्राय जेपि जाततश्याम तव रुद्रप्रणीतौ मानो महान्तमुदमानो अर्भकं मानवुक्षन्तमुदमानवुक्षितं मानोपदीप्तितरं मोदमादरं प्रियामानस्तनुवो रुद्ररीर्षः मानस्तोकेतनये मान आयुषमानो कोशमानो अश्वेषुरीर्षः वीरान्मानो रुद्रपामितोपतिर्हविष्णन्तो नमसा विधेमते नराते कोपमुदपूरुषज्ञे क्षयद्वीराय रक्षाजनो अधिदेव ब्रूह्यदासनः शर्म यच्छद्विपरः आह श्रुतिसुदण्डकयुवानं मृतं न भीममुपहद्मुग्रम् अन्यन्ते अस्मन्निभवन्तु सेनाः परिणो रुद्रस्य हेते वृणक्तु परिक्लेशस्य दुर्मतिरकायोः भगवद्भिस्तोकायतनयाय नडया निजुष्टं शिवतं शिवो न सुमना भव। तासामीशानो भगवः पराचीनामुपाकृतिः सहस्राणि सहस्रशो ये रुद्रादिभूम्याम् एषागुं सहस्रयोजने वदन्वानि तन्मसि तरिक्षे भवा अति नीलग्रीवा श्रुतिकण्ठा सर्वा अधः क्षमाचराः नीलग्रीवा श्रुतिकण्ठाधिपगुं रुद्रा उपश्रुताः ये वृक्षेषु सस्तिञ्चरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखाशक्तपर्दिनः। ये अन्नेषु विविद्यन्ति पात्रेषु विविधोज्जनान् ये पदां पद्रक्ष्यायिलभृदा ये तीर्थानि प्रसरन्ति शिखाबन्धो निषङ्गिणः ये एतावन्तश्च पूयागुंसश्च दिशो रुद्रावितस्तिरे येषागुं सहस्रयोजने वदन्वानि तन्मसि। दशप्रशीर्दश दक्षिणा दश प्रतीचेर्दशोदीचेर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयं हृदयं विष्णो यश्च नोद्वेषितम् ओजं वेददानि सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। तासां मृत्योमत्याय हन्तवे तां यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा। रुद्रमविशान्ततः तेनान्येनाध्यायस्व। विश्वक्षयस्व महेशौ मनसाय रुद्रं नमो ओदेद्धेवमसुरन्तुवस्य अयं मे विश्वदे एषो यगुं शिवाभिमर्शनः। मधुश्च मे सुमधुश्च मे मयश्च मे।